मित्राणि शुभसन्ध्या। काण्ट्राक्ट् हैस्कूल् टीचर् 20-22 निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते अद्य चतुर्थ मोक् टेस्ट् मध्ये वयं सम्प्रति उपस्थितः। अद्यापि रात्रौ 9 पेपर् 1 मध्ये जनरल् नोलेज् तः एकः विषयमपि ओडिशाप्रदेशस्य नदीनां सम्पर्के अपि चर्चां कुर्मः। किन्तु सम्प्रति आरम्भं कुर्मः एव अद्यतन मोक् टेस्ट्। इतः पूर्वमपि मोक् टेस्ट् त्रयं वयं कृतवन्तः। तद् उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। सम्प्रति आरम्भं कुर्मः एव। पश्यामः, प्रथमः प्रश्नः अस्ति संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षादानपद्धतितः एव अधिकाधिकप्रश्नाः सन्ति एव। शिक्षादानपद्धतितः एव प्रथमः प्रश्नः अस्ति कुशलतायाः परीक्षणम् अस्यां परीक्षायां भवति। वाचने कुशलताम् इति एकवारम् अवगच्छन्तु एव। मौखिकभाषणकौशलस्य एव विषये पृच्छति अत्र प्रश्नः एव। भाषणकौशल्यसम्पर्के प्रश्नः अस्ति एव। वाचने कुशलतायाः परीक्षणम् अस्यां परीक्षायां भवति। मौखिकपरीक्षायां, निबन्धात्मकपरीक्षायां, मेलापपरीक्षायां, संयोजकात्मकप्रश्नः इति। वाचनकौशलसम्बन्धी अस्ति, अतः सम्यक् उत्तरं भवति अत्र प्रथमविकल्पः एव। मौखिकपरीक्षायां वाचनकौशल्यसम्बन्धीय प्रश्नान् एव पृच्छन्ति। भाषणे सः कियत् सुदृढः अस्ति, एतादृशप्रश्नः वयं वाचनकौशल्यसम्बन्धीयप्रश्नान् वयं मौखिकपरीक्षाद्वारा कर्तुं शक्नुमः एव। अन्ये ये परीक्षाः सन्ति, निबन्धात्मकपरीक्षा भवतु अथवा मेलापपरीक्षा, एते सर्वे लिखिताः परीक्षाः भवन्ति। अतः सम्यक् विकल्पः प्रथमः एव भवति। परवर्ती प्रश्नं पश्यामः। द्वितीयः प्रश्नः अस्ति एकस्यां समावेशिकक्षायां बालाः अस्मिन् अधिकप्रमादानम् आचरन्ति। एका समावेशिकक्षा अस्ति। समावेशिकक्षा इति नाम समावेशिकक्षा इत्युक्ते किम् एकवारम् अवगच्छन्तु। समावेशी मध्ये सर्वे छात्राः भवन्ति, नाम तत्र दिव्याङ्गश्रेणीय छात्राः भवति, बहुभाषिकाः छात्राः भवति, सर्वे छात्राः तत्र नाम समावेशनं भवति एव। समावेशनम् इत्युक्ते सर्वेषाम् एकस्मिन् स्थाने एव समावेशनं भवति। समावेशिकक्षायां बालाः अस्मिन् अधिकं ध्यानम् आचरन्ति, अधिकं प्रमादम् आचरन्ति। समावेशिकक्षा मध्ये बालाः कस्मिन् क्षेत्रे अधिकं प्रमादम् आचरन्ति? पठने, लेखने, भाषणे, सर्वेषु अपि। समुचितविकल्पं यदि अत्र पश्यामः, अत्र समुचितविकल्पः भवति समावेशिकक्षा मध्ये छात्राः, बालाः अधिकं प्रमादं सर्वेषु अपि क्षेत्रेषु एव आचरन्ति एव। परवर्ती प्रश्नः अस्ति पारायणविधेः प्रयोगः शिक्षणे कदा भवति? पारायणविधि जानन्ति एव। पारायणम् इत्युक्ते यथा रामचरितमानसस्य पारायणं भवति, अष्टाध्यायी पारायणं यथा गुरुकुलेषु भवति, तथैव पारायणप्रयोगशिक्षणं कस्मिन् क्षेत्रे भवति? शिक्षणसमये, शिक्षणोपरान्त, शिक्षणपूर्वे न कोऽपि। पश्यामः चेत् पारायणं नाम इदानीमपि गुरुकुलेषु चलति, यद्यपि सम्प्रति नाम रटन प्रक्रिया अथवा पारायणपद्धत्यां प्रयोगः अधिकाधिकं न भवति, तथापि इदानीं गुरुकुलेषु प्रचलति एव। पारायणविधेः प्रयोगः शिक्षणे शिक्षणात् उपरान्त भवति। प्रारम्भिके समये शिक्षणं भवति, गुरुकुलेषु किं भवति तत्र सूत्रम् अथवा नियमस्य, श्लोकस्य इत्यादीनां पारायणं भवति, शिक्षकः अनुवाचनं करोति, तदुपरान्ते एव छात्राः तस्य पारायणं कुर्वन्ति एव। तदेव उच्यते एव पारायणपद्धतिः। प्रारम्भिकसमये शिक्षकस्य पाठनं समाप्तं भवति, तदुपरान्ते एव तद् कार्यं चलति, अतः शिक्षणोपरान्त इति सम्यक् उत्तरं भवति। व्याकरणं तावत् सैद्धान्तिकं तथा च व्यावहारिकम् इति वचनं भवान् भवति कियत् पर्यन्तं समर्थितवती? व्याकरणं सैद्धान्तिकम् अस्ति, पुनश्च व्यावहारिकम् अस्ति, नाम सिद्धान्तयुक्तम् अस्ति, पुनश्च व्यावहारिकयुक्तम् अस्ति। अनेन वाक्येन सह भवन्तः कियत् एतद् वाक्यं भवन्तः कियत् समर्थनं कुर्वन्ति इति प्रश्नं करोति एव। पूर्णसमर्थनं, पाक्षिकसमर्थनम्, अनङ्गीकारः, इदम् इत्थं वक्तुं न शक्यते। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। व्याकरणं सैद्धान्तिकम् अस्ति, अत्र ये नियमाः सन्ति ते नियमाः सिद्धान्तयुक्ताः सन्ति, तस्य खण्डनं कोऽपि कुत्रापि कर्तुं न पारयति। अतः व्याकरणनियमाः सैद्धान्तिकाः भवन्ति, पुनश्च व्यावहारिकमपि भवति। वाक्येषु अपि तस्य व्यवहारं कुर्मः चेत् समुचितं फलमपि वयं प्राप्नुमः। अतः सम्यक् उत्तरं भवति व्याकरणं तावत् सैद्धान्तिकं पुनश्च व्यावहारिकम्, एतत् अहं पूर्णं समर्थनं करोमि। परीक्षासु यदि एतादृशप्रश्नः आगच्छति, परीक्षकस्य चिन्तनं किम् अस्ति तत्तु भिन्नम् अस्ति, किन्तु प्रकृतदृष्ट्या एतत् पूर्णसमर्थनम् एव भवति एव। परवर्ती प्रश्नः अस्ति विद्यालये प्रार्थनासभायां नाटकानाम् अभिनयः भवति अस्मिन् विधौ? विद्यालये प्रार्थनासभा अस्ति, तत्र नाटकानाम् अभिनयः भवति। प्रायः अस्माकं ओडिशाप्रान्तस्य विद्यालयेषु एतादृशं नाम व्यवस्था नास्ति, किन्तु यत् केन्द्रीयविद्यालयः भवन्ति तत्र किं भवति प्रत्यहम् एकस्यां नाम एकभाषया एव अथवा भाषाद्वयं भवतु भाषात्रयं 3-4 भाषासु अपि कदाचित् किं भवति नाटकं ते प्रस्तुतं कुर्वन्ति। तत्र ये प्रमुखाः छात्राः भवन्ति ते किं कुर्वन्ति नाटकस्य आयोजनं कुर्वन्ति।
तद् नाटकद्वारा कस्य लाभः भवति इति प्रश्नं भवति। अत्र प्रार्थनासभामध्ये नाटकस्य यदा प्रस्तुतं भवति तेन किं लाभः भवति, अथवा तद् किं विधिः, का विधिः अस्ति तदेव। आदर्शनाविधि, रङ्गमञ्च अभिनयविधि, समवायविधि, कक्षानाट्यविधि। समीचीनम् उत्तरं यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति रङ्गमञ्च अभिनयविधि। प्रार्थनासभामध्ये यद् वयं नाटकस्य प्रस्तुतं कुर्मः तद् भवति रङ्गमञ्च अभिनयविधि। अनेनापि भाषणकौशलस्य अपि बुद्धिः भवति, भाषाज्ञानमपि वर्धते एव। अतः रङ्गमञ्च अभिनयविधिद्वारा किं कस्य कौशलस्य विकासं भवति इति प्रश्नं कदाचित् आगच्छति चेत् तत्र वक्तुं पारयामः यत् भाषणकौशलस्य वृद्धिः भवति इति। परवर्ती प्रश्नं पश्यामः। विद्यार्थीषु उच्चप्राथमिकस्तरे अथवा माध्यमिकस्तरे भाषायां रुचिसंवर्धनार्थम् अपेक्षितं किं नाम? इत्युक्ते सामान्यरूपेण प्रश्नम् अवगच्छन्तु, उच्चप्राथमिकस्तरे भवतु अथवा माध्यमिकस्तरे भवतु, भाषाक्षेत्रे रुचिवर्धनार्थं किं कर्तुं शक्नोति इति प्रश्नं करोति एव। विद्यार्थिनः पुस्तकानि पठितुं सूचिताः भवेयुः। बालानां कृते वदामः पुस्तकानि पठन्तु इति, एतत् समीचीनं वा? विद्यार्थी एव मौखिकरूपेण अधिकाधिक विवरणं देयं, मौखिकरूपेण अधिकं तेषां कृते किञ्चित् विवरणं दद्मः वा? विद्यार्थिभ्यः अधिकं श्रुतलेखनं देयं, श्रुतलेखनम् अधिकं कारयामः, तेन किं ते अधिकं नाम इच्छुकाः भविष्यन्ति वा भाषां पठितुं। विद्यार्थिनां व्याकरणज्ञानस्य वर्धनं कार्यमेव, अथवा विद्यार्थिनां कृते व्याकरणं दद्मः, व्याकरणकार्यम् अधिकं दद्मः, किं समीचीनं भवति? विकल्पाः विविधाः भवितुम् अर्हन्ति, किन्तु अत्र प्रायः 4 विकल्पाः सन्ति, 4 अपि एकः अपि विकल्पः कदाचित् न समीचीनम् इति भवन्तः चिन्तयन्ति, किन्तु पश्यामः चेत् तत्र समुचितविकल्पः भवति अन्यविकल्पानाम् अपेक्षया द्वितीयविकल्पः एव। विद्यार्थीनां कृते किं वदामः, मौखिकरूपेण अधिकाधिकव्यवहारं कर्तुं यदि सूचयामः, विद्यार्थिः मौखिकरूपेण अधिक व्यवहाराय यदि सूचकं दद्मः, मौखिकरूपेण भवन्तः वार्तालापं कुर्वन्तु, नाटकस्य प्रस्तुतिं कुर्वन्तु, अथवा तथैव चर्चासत्रं कुर्वन्तु, डिबेट् यथा भवति, एकं विषयं दद्मः भाषाक्षेत्रे, अस्मिन् विषये भवन्तः चर्चां कुर्वन्तु। एकं कथां श्रावयामः, सिंहशशकथा इति एकं कथां श्रावयामः, कथायाः श्रावणात् परमेव तेषां कृते तर्कं चर्चां कर्तुं वयं दद्मः सूचकं। सिंहः यथा अन्य पशूनां हत्याम् अकुर्वन् आसीत् समीचीनम् आसीत् वा, शशकस्य उपायः समीचीनः आसीत् वा, शशकः यत् अकरोत् तद् समीचीनम् आसीत् वा, चर्चानिमित्तं तेषां कृते सूचकं दद्मः। तेन तेषां किं नाम भाषा पठितुं रुचिवर्धनं भविष्यति। पुस्तकानि पठितुं दद्मः चेत् कदाचित् ते इच्छुकाः न भविष्यन्ति। अत्र पुस्तकस्थाने यदि एवं भवति कदाचित् विकल्पः बालसाहित्य, तर्हि कदाचित् सम्यक् भवितुम् अर्हति, अन्यथा नास्ति एव, सम्यक् विकल्पः द्वितीयः भवति। अनुवादभेदः नास्ति। एतेषु अनुवादस्य भेदः कुत्र नास्ति? अक्षरानुवाद, छायानुवाद, तथ्यानुवाद। अनुवाद यदि पश्यामः चेत् अस्माकं BSc ओडिशा मध्ये यदि पश्यामः, अत्र अनुवादविषये अनुवाद द्विविधम् इति एव लिखितमस्ति एव। एकमस्ति अक्षरानुवादः, अन्यमस्ति भावानुवादः इति तत्र वदति एव, किन्तु अत्र अनुवादः त्रिविधम् इति सूचयते, अक्षरानुवादः, छायानुवादः, तथ्यानुवादः, किन्तु अनुवादमध्ये तद् प्रयोगः नास्ति एव, उल्लिखितः तद् मध्ये नास्ति, तद् वर्तते एव चित्रानुवादः। अनुवादभेदः नाम अनुवादेषु न आगच्छति चित्रानुवादः। चित्रस्य अनुवादं कर्तुं न शक्नुमः, चित्रं दृष्ट्वा लेखितुं वयं पारयामः, चित्रं दृष्ट्वा वयं स्वभावं प्रकटयितुं शक्नुमः, किन्तु चित्रस्य अनुवादं कर्तुं न शक्नुमः एव, यतोहि एतत् किमस्ति, एकं सङ्केतम् अस्ति एव। अस्तु, परवर्ती यथा उदाहरणं रूपेण अत्र एकम् अहं चित्रं करोमि, यद् गृहस्य चित्रम् अस्ति, एतत् अनुवादं कर्तुं यदि अहं सूचयामि चेत् कदाचित् न सम्भवति एव। अतः अनुवादं किमस्ति, आक्षरिकं भवति, भावस्य अनुवादं भवति, किन्तु चित्रस्य न भवति एव। परवर्ती प्रश्नः अस्ति, मौखिकप्रस्तुतिकरणार्थं निम्नलिखितेषु का वा पद्धतिः योग्या नास्ति? मौखिकप्रस्तुतिकरणार्थम् अधोलिखितेषु का प्रस्तुतिः सम्यक् नास्ति इति पृच्छति। अत्यन्तं सरलः प्रश्नः। अद्य ये प्रश्नाः सन्ति प्रायः सरलाः प्रश्नाः एव अधिकाधिकाः सन्ति, तथा संशयाः न भविष्यन्ति इति चिन्तयामि। मौखिकप्रस्तुतिकरणार्थं निम्नलिखितेषु का वा पद्धतिः योग्या नास्ति? स्वरप्रस्तुति, काव्यपाठ, मुखनिःसृत मुखामुखी प्रस्तुति, फेस् टु फेस् यद् भवति, यथा आम्ने साम्ने इति नाम चर्चा नाम दूरदर्शनेषु आगच्छति एव, आम्ने साम्ने डिबेट् भवति, तथैव तद्वा साङ्केतिकभाषामाध्यमेन प्रस्तुति। मौखिकप्रस्तुतिकरणार्थम् इत्युक्ते भाषणकौशलस्य विकासार्थं कस्यचित् छात्रस्य भाषणकौशलस्य विकासं कर्तुं विविधाः उपायाः सन्ति। तत्र
सस्वरवाचनं चलति, काव्यपाठ सामूहिककाव्यपाठः प्रचलति, पुनश्च मुखामुखी प्रस्तुतिः भवति, इत्युक्ते आम्ने साम्ने यद् भवति खलु, अत्र कश्चन वक्ता भवति, सायङ्काले वयमपि पश्यामः एव, रात्रिकाले, सायं तु नास्ति, रात्रिकाले दूरदर्शनेषु आगच्छन्ति, जनद्वयं जनत्रयं भवन्ति, ते एकं विषयं स्वीकृत्य चर्चयन्ति एव, तदेव भवति मुखामुखी प्रस्तुतिः एव। पुनश्च साङ्केतिकभाषामाध्यमेन प्रस्तुतिः, साङ्केतिकभाषामाध्यमेन यदि वयम् अभ्यासं कुर्मः चेत् तेन भाषाविकासः न भवति एव, तेन मौखिकज्ञानस्य विकासः न भवति एव। परवर्ती प्रश्नः पश्यामः, अव्याकृति इति कस्य शिक्षणविधिः? अव्याकृति एतद् कस्य शिक्षणविधिः अस्ति? व्याकरणम्, आख्यायिका, रूपकस्य, काव्यस्य। आख्यायिका इत्युक्ते कथां भवति, रूपक इत्युक्ते नाटकं भवति, काव्य इत्युक्ते पद्यं भवति। अत्र अव्यय इति अस्ति, अव्याकृति इत्युक्ते अव्याकृति इति कस्य शिक्षणविधिः अस्ति इति पश्यामः चेत् तत्र समुचितविकल्पः भवति प्रथमः विकल्पः एव। अव्याकृतिः भवति व्याकरणशिक्षणस्य शिक्षणविधिः वर्तते एव। परवर्ती प्रश्नं पश्यामः, संज्ञानात्मकं विकासाय मनुष्याणां कृते मातृभाषा तथैव महत्त्वपूर्णा यथा मातृक्षीरम्। एतत् केन उक्तम्? इत्युक्ते संज्ञानात्मक विकासाय मनुष्याणां कृते मातृभाषा तथैव महत्त्वपूर्णा अस्ति यथा मातृक्षीरम्। एतत् केन उक्तं? राजर्षि टण्डन् महोदयः, राजवर्णमहोदयः, महात्मागान्धी, विवेकानन्दः। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। संज्ञानात्मक विकासार्थं मनुष्याणां कृते मातृभाषा तथैव महत्त्वपूर्णा अस्ति यथा मातृक्षीरम्। एतद् वदति महात्मागान्धी महोदय एव, महात्मागान्धी महोदयस्य एव एतत् उक्तिः अस्ति। मनुष्याणां कृते यथा मातृक्षीरम् अस्ति तथैव मातृभाषा आवश्यकी अस्ति। यदा कदापि एतादृशं प्रश्नम् आगच्छति महात्मागान्धी इति एव स्थापयति, तत्र महात्मागान्धी एव उक्तिः आसीत् एव। परवर्ती प्रश्नं पश्यामः, अन्वयव्यतिरेको विधिः कथं भवति? अन्वय इत्युक्ते अत्र जानन्ति एव, प्रायः अन्वयविधिः द्विविधम् अस्ति एव, सर्वत्र प्रचलति, खण्डान्वय, दण्डान्वय इति। किन्तु नाम BSc ओडिशा मध्ये यदि पुस्तके यदि पश्यन्ति, अत्र NCERT मध्ये अपि ते स्वीकुर्वन्ति। प्रायः NCERT मध्ये, क्षम्यताम्, NCT मध्ये संस्कृतविभागे यदस्ति सः अपि स्वीकरोति यद् अन्वयपद्धतिः द्विविधम् इति, अन्वय खण्डान्वय, दण्डान्वय। किन्तु अन्ये केषुचित् प्रान्तेषु ते अपि अन्वयव्यतिरेक इति अपि स्वीकुर्वन्ति, यथा राजस्थानमध्ये। अतः तदनुगुणमपि किञ्चित् वयं पश्यामः एव। अन्वयव्यतिरेकविधिमध्ये प्रारम्भिकसमये कस्य ग्रहणं भवति? उदाहरणानां प्राधान्यं भवति, अथवा सूत्रस्मरणस्य प्राधान्यं भवति, प्रकृतिप्रत्ययस्य प्राधान्यं भवति, अथवा पुस्तकस्य प्राधान्यं भवति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। यदि पश्यामः चेत् अन्वयव्यतिरेकविधिमध्ये प्रारम्भिकसमये आगच्छति प्रकृतिप्रत्ययस्य नियमः, प्रकृतिप्रत्ययस्य प्राधान्यं भवति। सूत्रस्मरणं तु कदापि न सम्भवति, यतोहि सूत्रस्मरणं व्याकरणक्षेत्रे आगच्छति। पुस्तकस्य प्राधान्यं तु दण्डान्वयमध्ये भवति एव। अतः सम्यक् विकल्पः अत्र अस्ति, प्रकृतिप्रत्ययस्य प्राधान्यं भवति अन्वयव्यतिरेकमध्ये। परवर्ती प्रश्नः अस्ति, यदि छात्रः कस्यचित् भाषायां पठितः यस्यां च तेषाम् अधिकारः सम्यक् नास्ति तर्हि? इत्युक्ते यदि छात्रः कस्यचित् भाषायां पठितः यस्यां च तेषाम् अधिकारः सम्यक् नास्ति तर्हि किं करणीयं? समीचीनविचाराणां भवितुं नार्हति। विद्यार्थिनां रटनाभ्यासस्य कश्चित् कृत्रिमः स्मरणस्य अभ्यासः कल्पयन्ति। विद्यार्थिनां कृते पठने आसक्तिः नश्यति। उपयुक्तेषु सर्वमपि सम्भवति। प्रश्नमत्र करोति, कस्यचित् भाषायां पठितः यस्यां च तेषाम् अधिकारः सम्यक् नास्ति चेत् किं भवति? इत्युक्ते अहम् इदानीं किं करोमि, एकं भाषां पाठयामि। इदानीं यदि अहं चाइनाभाषां पाठयामि, यथा छात्राणां रुचिः नास्ति एव चाइनाभाषा, चाइना तु बहु कष्टं भवति एव। अन्यमेकं भाषाविषये वदामि, तमिळभाषापाठनस्य व्यवस्थां कुर्मः। 5-7 छात्रान्, उत्कलीयछात्रान् तमिळकक्षामध्ये नीत्वा स्थापयामः एव। अनेन तेषां कः नाम कुत्र नष्टं भवति, तेषां कस्मिन् क्षेत्रे अधिकारः सम्यक् न भवति एव। अत्र समीचीनविचाराणां भवितुं नार्हति। तमिळ्भाषां वयं तमिळ्द्वारा प्रारम्भिकसमये पाठनस्य आरम्भं कुर्मः। ते तु विचाराणां भवितुं नार्हति, विचाराणि ते ग्रहीतुं न अर्हन्ति एव। विद्यार्थिनः रटनाभ्यासस्य कश्चित् कृत्रिमस्मरणस्य अभ्यासं कल्पयन्ति। यदि विद्यार्थिनः सन्ति तेषां कृते अभ्यस्यम् एतद् रटनं कृत्वा आगच्छन्तु, स्मरणं कृत्वा आगच्छन्तु इति आदेशः आगच्छति, ते रटनं कुर्वन्ति, कृत्रिमरूपेण किमपि कृत्वा रटनं कुर्वन्ति। एतदपि नाम किं भवति, समस्या एका अस्ति। विद्यार्थिनां पठने आसक्तिः नास्ति, ते पठितुमपि न इच्छन्ति। अहम् अनुक्षणं यदि तमिळभाषां यदि नीत्वा यदि योजयामि,
यदा शिक्षकः आगच्छति तत्र तु तमिळ्भाषां पाठयति, कदाचित् इच्छा न आगमिष्यति एव, आसक्तिः अपि तेषां पठने अपि इच्छा अपि गमिष्यति एव। अतः उपयुक्तेषु सर्वम् अपि सम्भवति इति अत्र सम्यक् उत्तरं भवति उपयुक्तेषु सर्वम् अपि इति। समुचितविकल्पः अत्र भवति उपयुक्तेषु सर्वम्। यदि एतादृशी स्थितिः आगच्छति तत्र छात्राणां विचाराणां सम्यक् विचारं न आगच्छति, ते रटनस्य प्रारम्भं कुर्वन्ति, ते पठने अपि आसक्तिः अपि न आगच्छति एव। परवर्ती प्रश्नं पश्यामः। उच्चस्तरीयकक्षासु संस्कृतव्याकरणं शिक्षणाय विधिः उपयुक्तः। उच्चस्तरीयकक्षासु संस्कृतव्याकरणपठनाय उपयुक्ता विधिः का अस्ति? माण्टेसरी विधि, अभिनय विधि, चित्रविधि, निगमनं विधि। माण्टेश्वरी विधि आगच्छति, जानन्ति एव, लेखनकौशलसम्पर्के माण्टेश्वरी विधि वदति। लेखनक्षेत्रे छात्राणां हस्तयोः कर्णयोः नेत्रयोः कार्यं चलति इति माण्टेश्वरी विधि वदति एव। अभिनयविधि नाटकशिक्षादाने आगच्छति, अत्र व्याकरणशिक्षादानविषये पृच्छति। चित्रविधि तु न सम्भवति एव, चित्रविधिद्वारा व्याकरणं पाठयितुं न सम्भवति, अतः सम्यक् भवति निगमनविधि। पद्धतिद्वयमस्ति, एकम् अस्ति आगमनं, क्षणमेकम्, एक प्रारम्भिकसमये अस्ति किम् अस्ति आगमनम्, अन्यमेकं भवति तथैव निगमनं। निगमनपद्धतिद्वारा किं भवति, प्रारम्भिकसमये उदाहरणानि वयं स्थापयामः, क्षम्यतां, निगमनविधिमध्ये प्रारम्भिकसमये आगच्छति अस्माकं नियमः आगच्छति, अनन्तरं किं भवति तत्र उदाहरणं वयं स्थापयामः। किन्तु आगमनविधिमध्ये प्रारम्भिकसमये आगच्छति उदाहरणं, तदुपरान्त आगच्छति नियमः। निगमनविधिमध्ये प्रारम्भिकसमये नियमः, तदुपरान्त आगच्छति उदाहरणम्। अतः उच्चस्तरीयकक्षासु वयम् एतत् चालयितुं शक्नुमः, प्रारम्भिकसमये नियमान् वक्तुं शक्नुमः, तदुपरान्त तत्र उदाहरणानि संस्थापयितुं शक्नुमः एव। अतः सम्यक् विकल्पः अत्र निगमनम् इति भवति। निगमनस्थाने यदि आगमनं भवति, अन्यत् त्रयः विकल्पाः भवन्ति चेत् तत्र आगमनम् इति चेतुं शक्नुवन्ति एव। परवर्ती प्रश्नः अस्ति एव। भाषाशिक्षणे भाषायाः आत्मसाक्षात्कारस्य सर्वाधिकं महत्त्वपूर्णम् अंशः अस्ति। भाषाशिक्षणे आत्मसाक्षात्कारः इत्युक्ते इण्टर्व्यू वत् इति चिन्तयन्तु एव। भाषाशिक्षणे भाषायाः आत्मसाक्षात्कारस्य सर्वाधिकं महत्त्वपूर्णः अंशः अस्ति। भाषा भाषणकौशलसन्दर्भे इति अवगच्छन्तु एव सामान्यरूपेण। श्रवणम् एवं पठनं, केवलं श्रवणं, केवलं पठनं, केवलं लेखनं। लेखनं तु न भविष्यति, यतोहि लेखनं तु लेखनकौशल्यसम्पर्कः अस्ति, वर्णयुक्तः अस्ति, अतः भाषायाः आत्मसाक्षात्कारस्य महत्त्वं नाम आत्मसाक्षात्कारक्षेत्रे न समागमिष्यति। यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति एव श्रवणम् एवं पठनम् इति। अत्र सम्यक् विकल्पः भवति श्रवणम् एवं पठनं। श्रवणम् एवं पठनद्वारा आत्मसाक्षात्कारं नाम स्वयं विषयं ग्रहीतुं शक्नुवन्ति एव। ग्रहणात्मकसन्दर्भे अस्ति। विषयग्रहणम् इत्युक्ते स्वयम् आत्मसात् कदा कुर्मः एव, यथा केचन जनाः भवन्ति, सर्वकारीयजनाः, ते किं कुर्वन्ति, धनम् आत्मसात् कुर्वन्ति। आत्मसात् इत्युक्ते स्वयमेव खादन्ति एव, स्वयं धनं स्वीकुर्वन्ति। तथैव वयं भाषां कदा स्वयं नाम ग्रहणं कुर्मः, यदा श्रवणं कुर्मः, पठनं कुर्मः, तदा एव भाषां किं भवति, आत्मसाक्षात्कारः भवति। स्वयमेव भाषामेव आत्मसात् करोति एव। परवर्ती प्रश्नं प्रति गच्छामः। नियमीक्रियते अध्यापकेन छात्रैः गृहकार्येण प्रस्तावना। नियमीकरणम् इति कः करोति इति प्रश्नं करोति एव। नियमीकरणम् अत्र करोति अध्यापकेन एव। नियमानां विषये कः सूचयति, अध्यापकः एव सूचयति। अतः समुचितविकल्पः अत्र भवति अध्यापकः इति। नियमस्य अर्थं छात्रः जानति कदाचित्, अतः एतद् न भवति, किन्तु अत्र सम्यक् विकल्पं यदि पश्यामः चेत् तत्र भवति नियमीकरोति अध्यापकः इति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति। भाषाशिक्षण अधिगमसामग्र्या अतिमुख्यसमस्या अस्ति। अतिमुख्यसमस्या अस्ति। भाषाशिक्षणे अधिगमसामग्र्या अतिमुख्यसमस्या का अस्ति? अल्पसमये अधिकविषयस्य उपलब्धि, अधिगमसामग्र्याः कठिनबिन्दूनाम् उपरि चित्तविवरणं। परवर्ती विकल्पः अस्ति पाठं प्रति विद्यार्थिनां श्रद्धावर्धनं, पुनश्च अध्यापने अध्यापकस्य न्यूनश्रमेण कार्यसिद्धिः। अधिगम सामग्री द्वारा किं भवति, टीचिंग लर्निंग मटेरियल्स द्वारा अध्यापने अध्यापकस्य न्यूनं श्रमं तत्र गच्छति। यथा अहमेकं सुभाषितं पाठयितुम् इच्छामि। हंसो हि क्षीरम् आदते तन्मिश्रात् वर्जयति अपः। एतत् सूक्तिं पाठयितुम् इच्छामि। तदर्थं यदि अहं तथैव हंसस्य एकं चित्रं स्वीकरोमि, पुनश्च क्षीरस्य यदि चित्रं स्वीकरोमि चेत् छात्राः तद् सुभाषितसूक्तिम् अनुक्षणमेव अवगन्तुम् अर्हन्ति। अतः अध्यापकस्य कार्यमत्र अत्र श्रमः अपि किञ्चित् किं भवति, श्रमः तु वर्धते, किन्तु पाठने श्रमः किञ्चित् न्यूनं भवति। पाठं प्रति विद्यार्थिनाम् अनेन अपि किं भवति, श्रद्धावर्धनं भवति अपि। किन्तु अधिगमसामग्री कठिनबिन्दूनाम् उपरि उचितविवरणं
उचितविवरणं प्रदानं करोति। इत्युक्ते पश्यन्तु, अध्यापने न्यूनं श्रमं करोति, एतदपि अत्रैव योजितः अभवत् एव, अवगच्छन्तु एव। नाम अत्रापि अल्पसमये अधिकविषय उपलब्धिः भवति, अत्रापि अभवत् एव। पाठं प्रति विद्यार्थीनामपि श्रद्धावर्धनं भवति। इत्युक्ते नाम अस्माकं अधिगमसामग्र्याः प्रयोगः कदा करणीयः अस्ति? यदा अस्माकं काठिन्यनिवारणं भवति, कुत्रचित् कष्टम् अस्ति, तत्र संशयनिवारणार्थमेव वयम् अधिगमसामग्रीणां प्रयोगं कुर्मः। अतः समुचितविकल्पः अत्र भवति। अधिगमसामग्र्याः प्रयोगः कुदा भवति इत्युक्ते काठिन्यबिन्दूनाम् उपरि उचितविवरणप्रदानार्थमेव वयं तस्य प्रयोगं कुर्मः। अतः एका नाम भाषाशिक्षणक्षेत्रे अधिगमसामग्र्याः एका समस्या एषा अस्ति। परवर्ती प्रश्नः अस्ति, उद्देश्यानाम् उचितमेलनं नास्ति। उद्देश्यानाम् उचितं मेलनं नास्ति। नाटकं संस्कारशिक्षणं, पद्यं रसानुभूति, व्याकरणं द्विभाषाज्ञानं, गद्यं ग्रहणाभिव्यक्ति। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव व्याकरणं द्विभाषाज्ञानम् इति। नाटकं किमर्थं पाठयामः? संस्कारशिक्षणार्थं। यथा रामायणनाटकस्य चरित्रचित्रणं भवति, अनेन किं संस्कारं वयं प्राप्नुमः एव। पद्यं रसानुभूतिप्राप्त्यर्थं चलति। गद्यं नाम स्वस्य अभिव्यक्तिप्रकटनार्थम् अथवा ग्रहणाभिव्यक्तिविकासार्थं चलति। किन्तु अत्र पश्यामः चेत् व्याकरणं द्विभाषाज्ञानार्थं न भवति। अतः सम्यक् विकल्पः अत्र व्याकरणं द्विभाषाज्ञानम् इति शुद्धम् उत्तरं भवत्येव। परवर्ती प्रश्नं पश्यन्तु, बुद्धिमता विद्यार्थीनाम् उच्चारणं तथा शब्दज्ञानम् उत्तमं भवति इति केन उक्तं? नाम टर्मेनन्, फिसरेण, थम्बया, एते सर्वे अपि। प्रश्नमेकवारम् अवगच्छन्ते। बुद्धिमता विद्यार्थीनाम् उच्चारण तथा शब्दज्ञानम् उत्तमं भवति। ये बुद्धिमतछात्राः भवन्ति तेषाम् उच्चारणं पुनश्च शब्दज्ञानम् एतद्द्वयं सम्यक् सर्वदा भवति। एतत् के उक्तवन्तः? अत्र पश्यामः चेत् समुचितविकल्पः भवति, एते सर्वे उक्तवन्तः। नाम टर्मेन् महोदय वदति यद् एतद् बुद्धिमतछात्राणाम् उच्चारणं पुनश्च शब्दज्ञानं सम्यक् अस्ति इति। फिसरेन् महोदय वदति, थम्बया महोदय वदति। अतः सम्यक् विकल्पः भवति, एते सर्वे अपि इति। परवर्ती प्रश्नं प्रति गच्छामः। उद्देश्यानाम् उचितमेलनं नास्ति। पुनश्च एतत् प्रश्नः आगच्छति एव, वारद्वयं द्वितीयवारम् अभवत्। उद्देश्यानाम् उचितमेलनं नास्ति। सम्यक् विकल्पः व्याकरणं पुनश्च द्विभाषाज्ञानम् इति। परवर्ती प्रश्नं पश्यन्तु, 20 प्रश्नः। शब्दानाम् अर्थस्पष्टीकरण अपेक्षया उत्तमा पद्धति। शब्दानाम् अर्थस्पष्टीकरणस्य अपेक्षया उत्तमपद्धतिः का अस्ति? शब्दानां विवरणं, शब्दकोशदृष्ट्या विवरणं, वाक्येषु शब्दप्रयोगद्वारा अर्थानाम् अनुमातुम् अवकाश प्रकल्पनं, भाषाशिक्षणमाध्यमेन शब्दार्थानां स्पष्टीकरणं। पश्यामः चेत् तत्र समुचितविकल्पः भवति प्रायः तृतीयविकल्पः एव। तृतीयविकल्पः एव अत्र सम्यक् विकल्पः भवति। शब्दानाम् स्पष्टीकरणाय अपेक्षा अत्र त्यजतु एव, अर्थस्पष्टीकरणाय उत्तमपद्धतिः का अस्ति? वाक्येषु शब्दप्रयोगद्वारा अर्थान् अनुमातुम् अवकाशप्रकल्पनमेव। सर्वदा काठिन्यनिवारणाय किं करणीयम्? अस्माकं पर्यायवाचिशब्द, विलोमशब्द अथवा वाक्येषु तस्य प्रयोगं कृत्वा तस्य अर्थं वक्तव्यमेव, साक्षात् कदापि न वक्तव्यमेव। परवर्ती प्रश्नं प्रति गच्छामः। 21 प्रश्नः अस्ति एव, व्याकरणपाठयोजनायां नास्ति। एतेषु कः व्याकरणपाठयोजनायां नास्ति एव, न आगच्छति एव। शुद्धसंस्कृतलेखनस्य योग्यता उत्पादनं, छात्राणां शब्दभण्डारस्य अभिवर्धनं, विचार अभिव्यक्तेः शक्ति उत्पादनं। पश्यामः चेत् अत्र समुचितविकल्पः तृतीयविकल्पः भवति, सी विकल्पः। यतोहि व्याकरणपाठयोजनायाः किमस्ति? उच्चारणशिक्षणं भवति, शुद्धलेखनं भवति, भाषाक्षेत्रे दक्षताप्राप्तिः भवति, किन्तु तत्र विचारणम् अभिव्यक्तिनिमित्तं किं व्याकरणस्य लक्ष्यं नास्ति। शब्दभण्डारस्य वृद्धिः अपि भवति, किन्तु विचार अभिव्यक्तिनिमित्तं गद्य एव मुख्यं भवति। अतः समुचितविकल्पः अत्र तृतीयः भवति एव। गद्यशिक्षणे पृच्छति चेत् तृतीयविकल्पः नाम गद्यशिक्षणे नाम किम् अत्यन्तम् आवश्यकमस्ति इत्युक्ते विचाराणाम् अभिव्यक्तिः इति तत्र सम्यक् उत्तरमपि भवति एव। परवर्ती प्रश्नं गच्छामः। निम्नलिखितेषु मुद्रितपाठ्यपुस्तक प्रयोग अपेक्षया द्वितीयभाषा अध्ययनार्थं सहायकं किम्? मुद्रितपाठ्यपुस्तक प्रयोग अपेक्षया, मुद्रित इत्युक्ते प्रिंटिंग पुस्तक अपेक्षया द्वितीयभाषा अध्ययनं सहायकं किम्? नाम मुद्रितपाठ्यपुस्तक अपेक्षया किम् अत्र अन्यमेकं सहायकं भवति इति पृच्छति एव। प्राकृतिक अभिगमः अथवा भाषाप्रवाहः, व्याकरण अनुवादपद्धतिः, सन्दर्भे उचित अधिगमः एव।
पश्यामः चेत् अत्र समुचितविकल्पः भवति एव। अत्र द्वितीयविकल्पः भाषाप्रवाहः एव अत्र समुचितविकल्पः भवति एव। मुद्रितपाठ्यपुस्तकप्रयोग अपेक्षया यदि वयं भाषाप्रवाहे यदि किञ्चित् ध्यानं दद्मः अथवा तत्र भाषा अध्यापनार्थं यदि वयं भाषाप्रवाहे ध्यानं दद्मः चेत् तत्र पुस्तकस्यापि आवश्यकता कदाचित् न भवति एव। परवर्ती प्रश्नं गच्छामः। दिव्याङ्गानां छात्राणां लेखनकौशलवर्धनार्थं कस्य आवश्यकता भवति? दिव्याङ्गछात्राणां कृते लेखनकौशलस्य वर्धनार्थं कस्य आवश्यकता भवति? विचाराणां मौलिकता, प्रतीकात्मकभाषायाः समीचीनशब्दावल्याः प्रयोगः, सुन्दराणि हस्ताक्षराणि। लेखनकौशलस्य दिव्याङ्गछात्राणां कृते यदि पश्यामः चेत् दिव्याङ्गछात्राः सन्ति कदाचित् सम्यक् रूपेण न लेखितुम् अर्हन्ति, अतः सुन्दरहस्ताक्षरे ध्यानं न दद्मः चेत् चलिष्यति। किन्तु समीचीनशब्दावल्याः प्रयोगः यदि ते कुर्वन्ति तर्हि स्वल्पशब्दैः एव ते अधिकं लेखितुं पारयन्ति, येन ते सफलतां निश्चयेन प्राप्स्यन्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। 24 प्रश्नः अस्ति। दोषपूर्णपठनाभ्यासस्य कारणेषु अन्यतमं कारणं न भवति। पठनाभ्यासस्य कारणेषु अन्यतमं कारणं किम् अस्ति एव? कारणं न भवति इति पृच्छति एव। बहुभाषाज्ञानं, दोषपूर्णपाठनाभ्यास, दोषरूपेण पाठनं पठामः चेत् तेषु कारणेषु अन्यतमं कारणं किं न भवति? द्विभाषाज्ञानं, कक्षायां बहुविद्यार्थिनां सम्मर्दः एव। अङ्गुलिदर्शनं, पठने चक्षु अक्षरं संयोगात् अङ्गुलिदर्शनं। सम्यक् विकल्पं यदि पश्यामः चेत् तत्र चतुर्थविकल्पः एव समुचितविकल्पः एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। बहुभाषिकता, भाषाशिक्षणे एका बाधा, भाषासंसाधनानां कृते प्रभावकारी, भाषा अधिगमे एकं महत्त्वपूर्णं संसाधनं, भाषा अधिगमे समस्या सृष्टिः करोति। बहुभाषिकता एका का अस्ति एव? भाषाशिक्षणे एका बाधा अस्ति अथवा भाषासंसाधनानां कृते प्रमादकारी अस्ति। प्रमादकारी इत्युक्ते सहायकी एव, प्रमादं ददाति एव। भाषाधिगमे एकं महत्त्वपूर्णं संसाधनम् इति, अथवा भाषाधिगमे समस्या सृष्टिः करोति। पश्यामः चेत् अत्र समुचितविकल्पः भवति भाषासंसाधनानां कृते प्रमादकारी भवति। यथा उदाहरणम् अत्र एकम् उपस्थापयामि एव। बहुभाषीयकक्षा अस्ति, तत्र किं भवति एव? यथा केन्द्रीयविद्यालये भवति एव, विभिन्नेषु प्रान्तेषु समागताः छात्राः सन्ति। तमिल्नाडुतः, केरलतः, कोच्चितः, अनेकेषु स्थानेषु छात्राः समागताः सन्ति एव। तस्मिन् समये किं भवति? इदानीं भवन्तः पाठनीयमस्ति। किं पाठनीयमस्ति? न भाषां पाठनीयं, संस्कृतं पाठनीयं। तस्मिन् समये किं करोति भवान्? संस्कृतेन पाठयति। इदानीं विभिन्नेषु प्रान्तेषु समागताः छात्राः सन्ति, अतः तत्र ते कया भाषा व्यवहरिष्यन्ति? संस्कृतेन व्यवहरिष्यन्ति। अतः बहुभाषिकता किं भवति? भाषासंसाधनरूपेण प्रमादकारी भवति वा सहायकी भवति एव, अन्यभाषां पाठयितुं सहायकी भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। शब्दज्ञानपद्धतेः कृते शिक्षणम् अधिगमसमस्या निम्नलिखितेषु केन निवारिता भवति? नाम शब्दज्ञाननिमित्तम् अधिगमसमस्यासु अधिगमसमस्यां निवारणार्थम् अधस्तनेषु का एका सहायिका भवति? क्रमिकवाक्यनिर्माणार्थं सहायेन, शुद्ध उच्चारणेन, बालः यथा विवरणात्मकं क्लेशस्य कुर्युः तेन उपयुक्तेषु सर्वम् अपि। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शब्दज्ञानपद्धतेः कृते शिक्षण अधिगमसमस्या निम्नलिखितेषु केन निवारिता भवति? शब्दज्ञानम् अस्ति, अतः शब्दज्ञाननिमित्तं सम्यक् रूपेण पश्यामः चेत् तत्र शुद्ध उच्चारणस्य आवश्यकम् अस्ति। यदि शुद्ध उच्चारणं यदि सम्यक् रूपेण न कुर्मः तर्हि शब्दज्ञानं न प्राप्नुमः। यथा उदाहरणम् एकं बहुवारं वदामि। गीतायाः प्रसिद्धं श्लोकम् अस्ति, यदा यदा हि धर्मस्य। किन्तु उत्कलप्रान्ते पश्यामः चेत् तस्य उच्चारणं किं भवति? जदा इति भवति। तदा छात्रः किं लिखिष्यति? अग्रिमदिवसे जदा एव लिखिष्यति, यदि स न जानाति चेत् जदा एव लिखिष्यति। अतः शब्दज्ञानस्य शिक्षणाय, शब्दज्ञानस्य मध्ये या समस्या अस्ति तस्य समाधानार्थं शुद्ध उच्चारणस्य यदि ज्ञानं दद्मः चेत् तेन अधिकः लाभः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। प्राथमिकस्तरे कथा तथा कवित्वम् अनयोः मध्ये अधस्तनेषु कः पक्षः साधु इति भवान् भवति चिन्तयति? ते मूल्यपूरकाः भवेयुः। कथा तथा कवित्वम् उभयमपि शब्दावली दृष्ट्या समृद्धो भवेताम्। विभिन्न मुख्यनामधेयानाम् उदाहरणानि पुनरावृत्ति बहुवारं धातव्यं। विशिष्टलेखनकानां कवित्वं तथा कथाश्च। समुचितविकल्पः यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति कथा तथा कवित्वम् उभयमपि शब्दावली दृष्ट्या समृद्धो भवेताम्। प्राथमिकस्तरे कथा तथा कवित्वम् अनयोः मध्ये अधस्तनेषु उचितं भवति। कथां वदामः, पुनश्च कवित्वं विषये अपि शब्दज्ञानमपि तेषां कृते सामान्यरूपेण यदि दद्मः चेत् बहु लाभदायकः भवति एव। परवर्ती प्रश्नं पश्यामः। कौशल उद्देशेषु निम्नलिखितेषु सम्बन्धः नास्ति। पठनं, लेखनं, श्रवणं, भाषायाम् आसक्ति।
पश्यामः चेत् तत्र समुचितविकल्पः भवति एव भाषायाम् आसक्तिः इति। नाम कौशलेषु निम्नलिखिते सम्बन्धितं नास्ति। पठनम् एकं कौशलम् अस्ति, लेखनं कौशलं वर्तते, श्रवणं कौशलं वर्तते, इतोपि भाषणम् इति नास्ति। भाषायाम् आसक्तिविषये नास्ति। भाषणम् इति भवति चेत् कौशले समागच्छति। आसक्तिः इत्युक्ते रुचिः आगच्छति, भाषा प्रति रुचिः आगच्छति, एतत् कौशलम् एकं नास्ति। समुचितविकल्पः अत्र भवति एव चतुर्थविकल्पः एव भाषायाम् आसक्तिः इति। परवर्ती प्रश्नं पश्यामः। लेखनपरम्परायाम् अधस्तनेषु किं सम्बन्धः अस्ति? कथाविचाराः कल्पना विरामचिह्नानां सम्यक् प्रयोगः समीचीनशब्दावली। लेखनपरम्परायाम् अधस्तनेषु किं सम्बन्धः अस्ति? लेखनेन सह कस्य सम्पर्कः अस्ति इति पृच्छति, साक्षात् सम्पर्कविषये। कथाविचारः आवश्यकी भवति एव। कल्पना चिन्तनमपि लेखनक्षेत्रे आवश्यकं भवति। विरामचिह्नानां सम्यक् प्रयोगः विषये कीदृशः भवति? यदि तत्र विरामचिह्नानां यदि सम्यक् रूपेण प्रयोगं न कुर्मः तेन किमपि लाभः नास्ति। अतः सम्यक् विकल्पः अत्र भवति विरामचिह्नानां सम्यक् प्रयोगः इति। समीचीनशब्दावली एतदपि न भवति एव। अतः सम्यक् विकल्पः अत्र भवति विरामचिह्नानां सम्यक् प्रयोगः एव लेखनपरम्परायाम् एकं सम्बन्धितं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती अन्तिमप्रश्नः अस्ति। भाषाविकासं प्रभावयितुं कारकम् अस्ति। भाषाविकासं प्रभावयितुं कः कारकः अस्ति एव? स्वास्थ्यं, बुद्धिः, वैयक्तिक असामता, उपयुक्तेषु सर्वमपि। भाषाविकासं यदि कुत्रचित् नाम विरामः आगच्छति, विकासः यदि न भवति, तदर्थं यदि कारकाणि भवन्ति तत् स्वास्थ्यं भवति, बुद्धिः भवति, वैयक्तिक असामनता अपि भवति। अतः समुचितविकल्पः भवति अत्र उपयुक्तेषु सर्वमपि। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं चर्चां कृतवन्तः नाम 30 प्रश्नानां सम्पर्के। रात्रौ नदीनां सम्पर्के स्वतन्त्र वीडियो अस्ति, द्रष्टुम् अर्हन्ति एव। मिलामः मित्राणि पुनश्च, तत्पर्यन्तं धन्यवादः। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्।